ॐ श्रीगुरुभ्यो नमः हरिः ॐ अथ वाक्सूक्तम् ॐ गाजत्रेण प्रतिमिमीते अर्कमर्केण सामत्रयिष्टुभेन वाकम् वाकेन वाकं द्विपदा चतुष्पदाक्षरेण मिमते सप्तवाणीः तस्याः समुद्रा अधिविक्षरन्ति तेन जीवन्ति प्रदिशश्चतस्रः तताहक्षरत्यक्षरं तद्विश्वमुपजीवति चत्वारि वाक्परिमिता पदानि तानि विदुर्ब्राह्मणा ये मनीषिणाः गुहात्रीणि निहितानेङ्गजन्ति तुरीयम् वाचो मनुष्या वदन्ति ससर्परीरमतिं बाधमाना बृहन्मिमायजमदग्निदत्ता आसूर्यस्य दुहिता तथा न श्रवो देवेष्वमृतमधुर्यम् ससर्परीरभरत्तोजमेभ्योऽधिश्रवः पाञ्चजन्यासु कृष्टिषु सा पक्ष्यानव्यमाजुर्दधानायां मे फलस्थितमदग्नजो दधुः यद्वाग्वदन्त्यविचेतना निराष्ट्री देवानान्निषसादमन्द्रा चतस्र ऊर्जन् दधुहे पयां सिक्वस्विदस्याः परमञ्जगामा देवीं वाचमजनयन्तदेवास्तां विश्वरूपाः पशवो वदन्ति सानो मन्द्रे शमूर्जन्दुहानाधे निर्वागस्मानुपसुष्टतैतो सक्तुमिवतितौ न पुनन्तो यत्र धीरा मनसा वाचमक्रता अत्रा सखा यः सख्यानि जानते भद्रैषां लक्ष्मीर्निहिताधिवाची हरिः ॐ।